श्री 10 महाविद्या स्तोत्रम्। नमस्ते चंडिके चंडी चंडमुंडविनाशिनी, नमस्ते कालिके काल महाभयविनाशिनी, शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं, जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं, करालां विकटां घोरां मुण्डमालाविभूषितां, हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां, हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां, मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीं, उग्रां उग्रमयीं उग्र तारां उग्रगणैर्युतां, नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां, प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं, आद्यामाद्यगुरोराद्याम् आद्यानाथ प्रपूजितां। श्रीदुर्गां धनदां अन्नपूर्णां पद्मां सुरेश्वरीं, प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बालां अबलागणभूषितां, शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं, सुन्दरीं तारिणीं सर्व शिवागणविभूषितां, नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां, सर्वसिद्धिप्रदां नित्यां अनित्यगणवर्जितां, सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां, विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं, महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं, रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं, भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं, चतुर्भुजां दशभुजां अष्टादशभुजां शुभां, त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां, अट्टहासां अट्टहास प्रियां धूम्रविनाशिनीं, कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं, षोडशीं विजयां भीमां धूम्रां च बगलामुखीं, सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं, पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे, शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात्
स्तोत्रपाठाद्धिसङ्करी चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्र ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं। गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं। आद्यामाद्यगुरोराद्याम् आद्यानाथ प्रपूजितां श्रीदुर्गां धनदां अन्नपूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां अनित्यगणवर्जितां सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति
सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिसङ्करी चतुर्दश्यां निशाभागे शनिभौमदिने तथा। निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्र ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्याम् आद्यानाथ प्रपूजितां। श्रीदुर्गां धनदां अन्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं। चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां अनित्यगणवर्जितां सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं
सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्र ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं। गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं। आद्यामाद्यगुरोराद्याम् आद्यानाथ प्रपूजितां श्रीदुर्गां धनदाम् अन्नपूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां
अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी चतुर्दश्यां निशाभागे शनिभौम दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्र ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्याम् आद्यानाथ प्रपूजितां श्रीदुर्गां धनदाम् अन्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं
भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्र ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्याम् आद्यानाथ प्रपूजितां श्रीदुर्गां धनदाम् अन्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां
महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिसङ्करी चतुर्दश्यां निशाभागे शनिभौम दिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्र ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्याम् आद्यानाथप्रपूजितां श्रीदुर्गां धनदाम् अन्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां
नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिसङ्करी चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्र ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्याम् आद्यानाथप्रपूजितां श्रीदुर्गां धनदाम् अन्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं
चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्र ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां
विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्याम् आद्यानाथ प्रपूजिताम् श्रीदुर्गां धनदाम् अन्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजाम् अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्र ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां
नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्याम् आद्यानाथ प्रपूजितां श्रीदुर्गां धनदां अन्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि
सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्राम् उग्रमयीम् उग्र ताराम् उग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्याम् आद्यानाथ प्रपूजितां श्रीदुर्गां धनदाम् अन्नपूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालाम् अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासाम् अट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी